लक्ष्मी स्तुति। नमो देवे महादेवी शिवाय सततं नमः। नमः प्रकृते भद्राय नियतावरणता समतां रौद्रायै नमो नित्याय गौरे दात्रे नमो नमः। जोष्णायै चेन्दुरूपिण्ये शुभाय सततं नमः। कल्याणे प्रणदानृत्ये सिद्ध्यै गुण्ये नमो नमः। नैकृत्ये कुप्रतां लक्ष्मी सर्वान्येते नमो नमः। दुर्गायै दुर्गपाराय साराय सर्वकारिण्ये ख्याते तदेव कृष्णाय दुर्गाय सततं नमः। अधसंज्ञानरौद्राय नमस्तस्यै नमो नमः। नमो जगत्प्रतिष्ठाय देवी कृते नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शक्तिका नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्येत प्रतीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शुद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्रे भूतानां च अखिलेषु या भूतेषु शरदं तस्य व्याप्ति देवी नमो नमः। चिद्रूपेण या कृष्णं एतद्व्याप्तिस्था जगते नमस्तस्यै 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 नमो नमः।